अथ श्री शिवाष्टकं प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजां भवद्धव्यभूतेश्वरं भूतनाथम् शिवशङ्करं शम्भुमिशानमीडे गलेरुण्डमालं तनोसर्पजालं महाकालकालं गणेशादिपालम् जटाजूटगङ्गोतरङ्गे विशालं शिवं शङ्करं शंभूमिशानमीडे मुदा मा करं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरन्तम् अनादिहृपारं महामोहमारम् शिवं शङ्करं शम्भुमिशानमीडे निवासं महाट्टाट्हासं महापापनाशं सदा सुप्रकाशम् गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमीडे गिरीन्द्रात्मजा सङ्गृहीतार्धदेहं गिरौ संस्थितं सर्वदापन्न गेहम् शिवं शङ्करं कपालं त्रिशूलं कराभ्यां दधानं पदाम्बोजनं रायकालं ददानम् बलिवर्धमानं सुराणां प्रधानम् शिवं शङ्करं शं शरच्चन्द्रगात्रं गणानन्दपात्रम् त्रिनेत्रं पवित्रं गणेशस्य मित्रम् अपर्णाकलत्रं सदा सच्चरित्रम् शिवं शङ्करं शम्भुमीशानमीडे हरम सर्पहारम चिता भूविहारम भवसारम सदा निर्कार सनोज दहत शिव शंकर शंभूमिशान स्वयं यहा प्रभाते नरशूलपाणे पठे स्तोत्र रत्नं त्विह प्राप्य रत्नं सुपुत्रं सुधान्यं सुमित्रं कलन्त्रं विचित्रे समाराध्यमोक्षं प्रयाति इति श्रीशिवाष्टकं सम्पूर्णम् ॐ नमः शिवाय